ॐ भवान्यै नमः। ॐ शङ्कराय नमः। ॐ दुर्गायै नमः। ॐ शिवाय नमः। ॐ जगदम्बायै नमः। ॐ महादेवाय नमः। ॐ पार्वत्यै नमः। ॐ त्रिलोचनाय नमः। ॐ कल्याण्यै नमः। ॐ रुद्राय नमः। ॐ कामाक्ष्यै नमः। ॐ नीलकण्ठाय नमः। ॐ मीनाक्ष्यै नमः। ॐ ईश्वराय नमः। ॐ गौर्यै नमः। ॐ शूलपाणये नमः। ॐ सर्वमङ्गलायै नमः। ॐ पिनाकिने नमः। ॐ प्रकृत्यै नमः। ॐ पशुपतये नमः। ॐ महाकाल्यै नमः। ॐ महाकालाय नमः। ॐ उमायै नमः। ॐ उमापतये नमः। ॐ सत्यै नमः। ॐ विरूपाक्षाय नमः। ॐ विश्वाधिकायै नमः। ॐ विश्वेश्वराय नमः। ॐ भैरव्यै नमः। ॐ भैरवाय नमः। ॐ त्रिपुरासुन्दर्यै नमः। ॐ चन्द्रशेखराय नमः। ॐ अन्नपूर्णायै नमः। ॐ गङ्गाधराय नमः। ॐ सर्वज्ञानमयायै नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ शिवदूत्यै नमः। ॐ कृत्तिवाससे नमः। ॐ ललितायै नमः। ॐ जटाधराय नमः। ॐ नारायण्यै नमः। ॐ शम्भवे नमः। ॐ माहेश्वर्यै नमः। ॐ हरये नमः। ॐ अपर्णायै नमः। ॐ कैलासवासिने नमः। ॐ कात्यायन्यै नमः। ॐ दिगम्बराय नमः। ॐ विन्ध्यवासिने नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सनातन्यै नमः। ॐ कपर्दिने नमः। ॐ महाशक्त्यै नमः। ॐ त्र्यम्बकाय नमः। ॐ चण्डिकायै नमः। ॐ व्योमकेशाय नमः। ॐ शुम्भासुरप्रमाथिन्यै नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ निशुम्भभञ्जिन्यै नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कालरात्र्यै नमः। ॐ कालकालाय नमः। ॐ चामुण्डायै नमः। ॐ मुण्डमालिने नमः। ॐ ईशान्यै नमः। ॐ भवाय नमः। ॐ योगिन्यै नमः। ॐ योगेश्वराय नमः। ॐ सर्वज्ञायै नमः। ॐ सर्वज्ञाय नमः। ॐ शैलपुत्र्यै नमः। ॐ वृषवामनाय नमः। ॐ ब्रह्मचारिण्यै नमः। ॐ नागभूषणाय नमः। ॐ चन्द्रघण्टायै नमः। ॐ प्रमथाधिपाय नमः। ॐ कूष्माण्डायै नमः। ॐ खट्वाङ्गधारिणे नमः। ॐ स्कन्दमात्रे नमः। ॐ गुहप्रियाय नमः। ॐ कात्यायन्यै नमः। ॐ पञ्चवक्त्राय नमः। ॐ कालरात्र्यै नमः। ॐ भीमाय नमः। ॐ महागौर्यै नमः। ॐ उग्राय नमः। ॐ सिद्धिदात्र्यै नमः। ॐ अवधूताय नमः। ॐ राजराजेश्वर्यै नमः। ॐ मृत्युञ्जयाय नमः। ॐ मोक्षदायिन्यै नमः। ॐ सद्गतये नमः। ॐ सर्वलोकेश्वर्यै नमः। ॐ वैद्यनाथाय नमः। ॐ सिंहवाहिन्यै नमः। ॐ डमरूपाणये नमः। ॐ शूलधारिण्यै नमः। ॐ अघोराय नमः। ॐ सुभद्रायै नमः। ॐ विरूपाक्षाय नमः। ॐ मन्त्रमय्यै नमः। ॐ प्रणवाक्षराय नमः। ॐ सर्वमङ्गलायै नमः। ॐ सदानन्दाय नमः। ॐ जगज्जनन्यै नमः। ॐ विश्वनाथाय नमः। ॐ आदिप्रकृत्यै नमः। ॐ भवानी शङ्कराय नमः। ॐ भवान्यै नमः। ॐ शङ्कराय नमः। ॐ दुर्गायै नमः। ॐ शिवाय नमः। ॐ जगदम्बायै नमः। ॐ महादेवाय नमः। ॐ पार्वत्यै नमः। ॐ त्रिलोचनाय नमः। ॐ कल्याण्यै नमः। ॐ रुद्राय नमः। ॐ कामाक्ष्यै नमः। ॐ नीलकण्ठाय नमः। ॐ मीनाक्ष्यै नमः। ॐ ईश्वराय नमः। ॐ गौर्यै नमः। ॐ शूलपाणये नमः। ॐ सर्वमङ्गलायै नमः। ॐ पिनाकिने नमः। ॐ प्रकृत्यै नमः। ॐ पशुपतये नमः। ॐ महाकाल्यै नमः। ॐ महाकालाय नमः। ॐ उमायै नमः। ॐ उमापतये नमः। ॐ सत्यै नमः। ॐ विरूपाक्षाय नमः। ॐ विश्वाधिकायै नमः। ॐ विश्वेश्वराय नमः। ॐ भैरव्यै नमः। ॐ भैरवाय नमः। ॐ त्रिपुरासुन्दर्यै नमः। ॐ चन्द्रशेखराय नमः। ॐ अन्नपूर्णायै नमः। ॐ गङ्गाधराय नमः। ॐ सर्वज्ञानमयायै नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ शिवदूत्यै नमः। ॐ कृत्तिवाससे नमः। ॐ ललितायै नमः। ॐ जटाधराय नमः। ॐ नारायण्यै नमः। ॐ शम्भवे नमः। ॐ माहेश्वर्यै नमः। ॐ हरये नमः। ॐ अपर्णायै नमः। ॐ कैलासवासिने नमः। ॐ कात्यायन्यै नमः। ॐ दिगम्बराय नमः। ॐ विन्ध्यवासिने नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सनातन्यै नमः। ॐ कपर्दिने नमः। ॐ महाशक्त्यै नमः। ॐ त्र्यम्बकाय नमः। ॐ चण्डिकायै नमः। ॐ व्योमकेशाय नमः। ॐ शुम्भासुरप्रमाथिन्यै नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ निशुम्भभञ्जिन्यै नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कालरात्र्यै नमः। ॐ कालकालाय नमः। ॐ चामुण्डायै नमः। ॐ मुण्डमालिने नमः। ॐ ईशान्यै नमः। ॐ भवाय नमः। ॐ योगिन्यै नमः। ॐ योगेश्वराय नमः। ॐ सर्वज्ञायै नमः। ॐ सर्वज्ञाय नमः। ॐ शैलपुत्र्यै नमः। ॐ वृषवामनाय नमः। ॐ ब्रह्मचारिण्यै नमः। ॐ नागभूषणाय नमः। ॐ चन्द्रघण्टायै नमः। ॐ प्रमथाधिपाय नमः। ॐ कूष्माण्डायै नमः। ॐ खट्वाङ्गधारिणे नमः। ॐ स्कन्दमात्रे नमः। ॐ गुहप्रियाय नमः। ॐ कात्यायन्यै नमः। ॐ पञ्चवक्त्राय नमः। ॐ कालरात्र्यै नमः। ॐ भीमाय नमः। ॐ महागौर्यै नमः। ॐ उग्राय नमः। ॐ सिद्धिदात्र्यै नमः। ॐ अवधूताय नमः। ॐ राजराजेश्वर्यै नमः। ॐ मृत्युञ्जयाय नमः। ॐ मोक्षदायिन्यै नमः। ॐ सद्गतये नमः। ॐ सर्वलोकेश्वर्यै नमः। ॐ वैद्यनाथाय नमः। ॐ सिंहवाहिन्यै नमः। ॐ डमरूपाणये नमः। ॐ शूलधारिण्यै नमः। ॐ अघोराय नमः। ॐ सुभद्रायै नमः। ॐ विरूपाक्षाय नमः। ॐ मन्त्रमय्यै नमः। ॐ प्रणवाक्षराय नमः। ॐ सर्वमङ्गलायै नमः। ॐ सदानन्दाय नमः। ॐ जगज्जनन्यै नमः। ॐ विश्वनाथाय नमः। ॐ आदिप्रकृत्यै नमः। ॐ भवानी शङ्कराय नमः। ॐ भवान्यै नमः। ॐ शङ्कराय नमः। ॐ दुर्गायै नमः। ॐ शिवाय नमः। ॐ जगदम्बायै नमः। ॐ महादेवाय नमः। ॐ पार्वत्यै नमः। ॐ त्रिलोचनाय नमः। ॐ कल्याण्यै नमः। ॐ रुद्राय नमः। ॐ कामाक्ष्यै नमः। ॐ नीलकण्ठाय नमः। ॐ मीनाक्ष्यै नमः। ॐ ईश्वराय नमः। ॐ गौर्यै नमः। ॐ शूलपाणये नमः। ॐ सर्वमङ्गलायै नमः। ॐ पिनाकिने नमः। ॐ प्रकृत्यै नमः। ॐ पशुपतये नमः। ॐ महाकाल्यै नमः। ॐ महाकालाय नमः। ॐ उमायै नमः। ॐ उमापतये नमः। ॐ सत्यै नमः। ॐ विरूपाक्षाय नमः। ॐ विश्वाधिकायै नमः। ॐ विश्वेश्वराय नमः। ॐ भैरव्यै नमः। ॐ भैरवाय नमः। ॐ त्रिपुरासुन्दर्यै नमः। ॐ चन्द्रशेखराय नमः। ॐ अन्नपूर्णायै नमः। ॐ गङ्गाधराय नमः। ॐ सर्वज्ञानमयायै नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ शिवदूत्यै नमः। ॐ कृत्तिवाससे नमः। ॐ ललितायै नमः। ॐ जटाधराय नमः। ॐ नारायण्यै नमः। ॐ शम्भवे नमः। ॐ माहेश्वर्यै नमः। ॐ हरये नमः। ॐ अपर्णायै नमः। ॐ कैलासवासिने नमः। ॐ कात्यायन्यै नमः। ॐ दिगम्बराय नमः। ॐ विन्ध्यवासिने नमः। ॐ भस्मोद्धोलितविग्रहाय नमः। ॐ सनातन्यै नमः। ॐ कपर्दिने नमः। ॐ महाशक्त्यै नमः। ॐ त्र्यम्बकाय नमः। ॐ चण्डिकायै नमः। ॐ व्योमकेशाय नमः। ॐ शुम्भासुरप्रमाथिन्यै नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ निशुम्भभञ्जिन्यै नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कालरात्र्यै नमः। ॐ कालकालाय नमः। ॐ चामुण्डायै नमः। ॐ मुण्डमालिने नमः। ॐ ईशान्यै नमः। ॐ भवाय नमः। ॐ योगिन्यै नमः। ॐ योगेश्वराय नमः। ॐ सर्वज्ञायै नमः। ॐ सर्वज्ञाय नमः। ॐ शैलपुत्र्यै नमः। ॐ वृषवामनाय नमः। ॐ ब्रह्मचारिण्यै नमः। ॐ नागभूषणाय नमः। ॐ चन्द्रघण्टायै नमः। ॐ प्रमथाधिपाय नमः। ॐ कूष्माण्डायै नमः। ॐ खट्वाङ्गधारिणे नमः। ॐ स्कन्दमात्रे नमः। ॐ गुहप्रियाय नमः। ॐ कात्यायन्यै नमः। ॐ पञ्चवक्त्राय नमः। ॐ कालरात्र्यै नमः। ॐ भीमाय नमः। ॐ महागौर्यै नमः। ॐ उग्राय नमः। ॐ सिद्धिदात्र्यै नमः। ॐ अवधूताय नमः। ॐ राजराजेश्वर्यै नमः। ॐ मृत्युञ्जयाय नमः। ॐ मोक्षदायिन्यै नमः। ॐ सद्गतये नमः। ॐ सर्वलोकेश्वर्यै नमः। ॐ वैद्यनाथाय नमः। ॐ सिंहवाहिन्यै नमः। ॐ डमरूपाणये नमः। ॐ शूलधारिण्यै नमः। ॐ अघोराय नमः। ॐ सुभद्रायै नमः। ॐ विरूपाक्षाय नमः। ॐ मन्त्रमय्यै नमः। ॐ प्रणवाक्षराय नमः। ॐ सर्वमङ्गलायै नमः। ॐ सदानन्दाय नमः। ॐ जगज्जनन्यै नमः। ॐ विश्वनाथाय नमः। ॐ आदिप्रकृत्यै नमः। ॐ भवानी शङ्कराय नमः।